मङ्गलश्लोकं वदन्तु। सूर्यनारायणं वन्दे देवीं पुरन्दरीं गुरून् अधिगतार्थांश्च निरन्तरमहं भजे। पूर्वस्मिन् वर्गे अस्माभिः प्रायः वेदस्य विचारः कृतः आसीत्। वेदः कतिविधः इति परिभाषायाम् उक्तं द्विविधः। मंत्रभागः ब्राह्मणभागश्चेति। मंत्रभागः ब्राह्मणभागः। मंत्रभागस्य तु लक्षणमुक्तमस्ति। प्रयोगकाले अनुष्ठानकाले द्रव्यदेवतादि स्मारणं मंत्राणां प्रयोजनमिति। ब्राह्मणभागः इत्युक्ते विधायकं वाक्यं ब्राह्मणम् अर्थात् विधिवाक्यम् इत्यर्थः। अस्माभिः प्रायः विधिवाक्येषु चातुर्विध्यम् अर्थसंग्रहे न्यायप्रकाशे च पठितं पूर्वम्। उत्पत्तिविधिः, विनियोगविधिः, अधिकारविधिः, प्रयोगविधिः इति। इदानीं तेषामेव तावत् ब्राह्मणवाक्य अन्तर्भावः, तेषां विधिवाक्यानां ब्राह्मणवाक्येषु एव अन्तर्भावः प्रकटितः अस्ति परिभाषाकारैः। तथा पश्यामः चेत् परिभाषानुसारं ब्राह्मणवाक्येषु भेदाः सन्ति। केते भेदाः इत्यपि पूर्वस्मिन् वर्गे अस्माभिः चिन्तितं। केते भेदाः इत्युक्ते कर्मोत्पत्तिवाक्यं, गुणवाक्यं, फलवाक्यं, फलायगुणवाक्यं, सगुणकर्मोत्पत्तिवाक्यं, सफलकर्मोत्पत्तिवाक्यम्। एवं प्रकारेण भेदाः प्रदर्शिताः सन्ति। ब्राह्मणवाक्येषु कति भेदाः इत्युक्ते पञ्चभेदाः। एकैकस्यापि विवरणम् अस्माभिः चिन्तितं पूर्वं। कर्मोत्पत्तिवाक्यं कथं भवति इत्युक्ते येन वाक्येन इदं कर्म कर्तव्यम् इति विधानमस्ति, तत् वाक्यं, तादृशं वाक्यं कर्मोत्पत्तिवाक्यं। यथा अग्निहोत्रं जुहोति। कर्मोत्पत्तिवाक्यस्य एकम् उदाहरणं किम् इत्युक्ते अग्निहोत्रं जुहोति। अर्थात् अनेन वाक्येनैव तावत् अग्निहोत्रकर्मानुष्ठानं कर्तव्यम् इति विधानमस्ति। अनन्तरं द्वितीयं भवति गुणवाक्यं। गुणवाक्यस्य लक्षणं किम् इत्युक्ते विहिते कर्मणि तदङ्गतया द्रव्यदेवतादिविधायकं वाक्यं गुणवाक्यं। कर्म विधानमस्ति, कर्म प्राप्तमस्ति। केन प्राप्तमस्ति इत्युक्ते उत्पत्तिवाक्येन प्राप्तमस्ति, कर्मोत्पत्तिवाक्येन प्राप्तमस्ति। किं कर्म प्राप्तमस्ति? अग्निहोत्रं जुहोति इत्यनेन अग्निहोत्रकर्म प्राप्तमस्ति। विहिते कर्मणि तदङ्गतया, कर्मणः अङ्गत्वेन द्रव्यं वा देवतां वा यत्र विधानमस्ति तत्तावत् तादृशं वाक्यं गुणवाक्यम् इति उच्यते। उदाहरणं किम् इत्युक्ते, उदाहरणं किं? गुणवाक्यं दध्ना जुहोति। अर्थात् अत्र दधिरूपद्रव्यं विधीयते। किमुद्दिश्य विधीयते? अग्निहोत्रहोम उद्दिश्य। अग्निहोत्रकर्म केन प्राप्तमस्ति इत्युक्ते अग्निहोत्रं जुहोति इत्यनेन। अतः प्राप्ते कर्मणि गुणमात्रस्य विधानम् अत्र भवति। अतः गुणवाक्यम् इति उच्यते। तत्र विशिष्य अस्माभिः एतदपि चिन्तितमस्ति। गुणवाक्येषु दद्ना जुहोति, व्रीहीन् प्रोक्षति, व्रीहीन् अवहन्ति, व्रीहिभिर्यजेत, पशुना यजेत। सर्वत्र तावत् प्रायः अङ्गविधानं भवति। सत्यं संस्काररूपं वा द्रव्यरूपं वा देवतारूपं वा अङ्गानां यत्र विधानं भवति तत् तावत् गुणवाक्यमिति उच्यते। केवलं गुणवाक्यमेव अस्ति चेत् प्रयोजनं नास्ति। यावत्पर्यन्तं कर्मणि विनियोगः न भवति, कर्मप्राप्तिः न भवति, कर्मणि अनुष्ठानं न सिद्ध्यति, तावत्पर्यन्तं केवलं वाक्येनैव गुणं विधानमस्ति इति वक्तुं न शक्यते। अतः कर्म अपेक्षते।
प्राप्तकर्मानुरोधेन कर्म उद्दिश्य तावत् गुणस्य विधानं भवति इति अस्माभिः चिन्तनीयम्। एवम् अग्रे पश्यामः चेत् फलवाक्यम्। इदानीं कर्म प्राप्तं गुणस्यापि प्राप्तिः अस्ति, अवशिष्टं किम् इत्युक्ते फलं। यतोहि फलमुद्दिश्य कर्मानुष्ठानं भवति। अतः आर्थिभावनायाम् उच्यते किं भावयेत् स्वर्गं भावयेत्, केन भावयेत् यागेन भावयेत्, कथं भावयेत् प्रयाजाद्यङ्ग अनुष्ठानेन भावयेत्। सत्यम् आर्थिभावनायाम् अंशत्रयं यदा विचार्यते तस्मिन् समये अस्माभिः ज्ञायते तत्र फलमपि मुख्यं भवति, फलोद्देशेन कर्मानुष्ठानं भवति। अतः फलवाक्यम् इति उच्यते। अस्यैव नामान्तरं तावत् अन्येषु अर्थसङ्ग्रहादिषु अधिकारवाक्यम् अधिकारविधिः इति नाम्ना व्यवहारः कृतः अस्ति। इदानीम् अस्य किं लक्षणम् उक्तमस्ति इत्युक्ते उत्पन्नस्य कर्मणः फलाकाङ्क्षायां फलसम्बन्धबोधको विधिः फलविधिः। उत्पन्नस्य कर्मणः उत्पत्तिवाक्येन प्राप्तस्य कर्मणः फलसम्बन्धः अत्र बोध्यते। ज्ञातम्? अत्र उत्पत्तिवाक्येन कर्म विधानं प्राप्तमस्ति अग्निहोत्रं जुहोति इत्यनेन। तस्य प्राप्तकर्मणः केवलं फलविधानम् अत्र भवति। कथम् इत्युक्ते यथा अग्निहोत्रं जुहुयात् स्वर्गकामः, अग्निहोत्रं जुहुयात् स्वर्गकामः, स्वर्गरूपफलमुद्दिश्य अग्निहोत्रहोमानुष्ठानं कर्तव्यम् इति अत्र ज्ञानं मिलति। अर्थात् अग्निहोत्रकर्मणः फलम् अत्र विधानमस्ति। अतः फलवाक्यम् इति उच्यते। अत्र यः स्वर्गं कामयते सः तत्साधनत्वेन अग्निहोत्रनामकं होमं भावयेत् कुर्यात् इति अग्निहोत्र वाक्य उत्पन्नस्य कर्मणः फलसम्बन्धो बोध्यता इति फलवाक्यम् इदम्। अर्थात् यः स्वर्गरूपं फलम् इच्छति सः तत्साधनत्वेन अग्निहोत्रहोमानुष्ठानं कर्तव्यम् इति अनेन वाक्येन फलवाक्येन ज्ञातं भवति। पूर्वम् उत्पत्तिवाक्ये केवलं कर्मविधानं, गुणवाक्ये केवलं गुणस्य विधानम्, अत्र फलस्यापि विधानमस्ति इति विशेषः। अनन्तरं पश्यामः फलाय गुणवाक्यं। ब्राह्मणवाक्येषु एव चतुर्थः प्रकारः फलाय गुणवाक्यं। प्राप्तं कर्माश्रित्य फलाय गुणविधौ फलाय गुणवाक्यं। कर्म इदानीं प्राप्तम्, अग्निहोत्रं जुहोति इत्येव एकं स्वीकुर्मः अस्माभिः। उदाहरणार्थम् एकम् अग्निहोत्रं जुहोति इत्यनेन कर्म प्राप्तमस्ति। तत् प्राप्तकर्मानुरोधेन प्राप्तकर्म आश्रित्य फलाय गुणविधौ फलमपि प्राप्तुं गुणस्य विधानं भवति चेत् अत्र होमः आश्रयः भवति। फलाय गुणस्य विधानं भवति। फलार्थं गुणस्य विधानं भवति इत्युक्ते तत्र कर्मानुष्ठानं विना केवलं तावत् गुणस्य विधानं न भवति। अतः अत्र होमः आश्रयः भवति, गुणस्य आश्रयः भवति। उदाहरणं किमस्ति? यथा दद्नेन्द्रियकामस्य जुहुयात् इति। इदानीं दद्ना स्वर्गं भावयेत् इति उच्यते चेत् भवितुम् अर्हति वा? न भवति। दद्ना साक्षात् स्वर्गरूपफलसिद्धिः न भवति। तर्हि कथं भवति? यदा होमे विनियोगः भवति, दद्नः होमे विधानम्, अनन्तरं होमाश्रितदद्ना स्वर्गरूपफलम्। एवं रूपेण तत्र प्रक्रिया भवति। केवलं दद्यादि द्रव्याणि स्वर्गादिफलम् उत्पादयन्ति चेत् अस्माकं गृहेपि दधि अस्ति, स्वर्गोत्पत्तिः स्यात्। तथा नास्ति। यावत्पर्यन्तं दद्नः होमे विधानं न भवति
विनियोगः न भवति तावत्पर्यन्तं तत्र दद्मः होमसम्बन्धः नास्ति चेत् तत्र स्वर्गादिफल उत्पत्तिः न भवति। अतः अत्र एवं दद्ना इन्द्रियकामस्य जुहुयात्। अग्निहोत्र वाक्योत्पन्नं होममाश्रित्य इन्द्रियरूपफलाय दधिरूपो गुणो विधीयते। अग्निहोत्रं जुहोति इत्यनेन प्राप्त कर्मणाम् उद्दिश्य दधि विधानेन, दधि विधानमपि किमर्थम् इत्युक्ते इन्द्रियरूपफलार्थम्। इन्द्रियरूपफलकामना अस्ति, इन्द्रियरूपफलकामनायां होमाश्रितदद्ना अनुष्ठानं कर्तव्यं। दद्नः होमे अनुष्ठानं कर्तव्यम्। इदानीम् अग्निहोत्रम् अनुष्ठानं भिन्नभिन्नप्रयोजनमुद्दिश्यापि कुर्वन्ति, सत्यं। तत्र कामनायां भेदः भवति जनानाम्। अत्र इन्द्रियकामनरूपफलम् अपेक्षते चेत् तत्र दद्ना अग्निहोत्रहोमानुष्ठानं कर्तव्यम्। अग्निहोत्र वाक्योत्पन्ने होमाश्रिते इन्द्रियरूपफलाय दधिरूपो गुणो विधीयते। होमाश्रितेन दद्ना इन्द्रियरूपं फलं भावयेत्। होमाश्रितदद्ना इन्द्रियरूपं फलं भावयेत् इति। होमाश्रितेन अर्थात होमकारकीभूतेन इत्यर्थः। दद्ना होमं भावयेत् इत्यत्र दद्ना होमः अनुष्ठीयते। तत्र दधिरूपद्रव्येण होमस्य अनुष्ठानं प्रथमं भवति। अनन्तरं होमानुष्ठानेन होमेन किं भवति, इन्द्रियरूपफलं मिलति। अयमेव गुणविधिः, अयमेव गुणविधिः, गुणकामविधिः इत्यपि उच्यते। एतदेव तावत् गुणकामनाविधिः। गुणस्यापि विधानमस्ति, कामनायाः अपि विधानमस्ति। दद्ना इन्द्रियरूपफलं भावयेत्। केन? होमाश्रितदद्ना। होमः अत्र आश्रयत्, अतः धात्वर्थस्य कदाचित् आश्रयत्वेनापि अन्वयः भवति। पूर्वम् अस्माभिः श्रुतमस्ति धात्वर्थस्य करणत्वेन अन्वयः, धात्वर्थस्य साध्यत्वेन अन्वयः। इदानीं धात्वर्थस्य तावत् होमस्य आश्रयत्वेनापि अन्वयः। कुत्र अस्ति उदाहरणम् इत्युक्ते दद्नेन्द्रियकामस्य जुहुयात् इत्यत्र धात्वर्थः साध्यत्वेन न अन्वेति, अनन्तरं साधनत्वेन न अन्वेति, किन्तु आश्रयत्वेन अन्वेति इत्यपि अस्माभिः चिन्तनीयम्। एवम् अनन्तरं प्रकारः अनन्तरं भवति सगुणकर्मोत्पत्तिवाक्यम्। एतत्तु बहु विशिष्टमस्ति। सगुणकर्मोत्पत्तिवाक्यम्। अत्र गुणस्यापि विधानं भवति, कर्मणः अपि विधानं भवति। अवगतं? पूर्वस्मिन् वाक्ये गुणस्य विधानमासीत्, फलस्य विधानमपि आसीत्। इदानीं गुणस्य विधानं भवति, अनन्तरं कर्मणः अपि विधानं भवति। कुत्र इत्युक्ते द्रव्यदेवतादि गुणविशिष्टकर्मविधायकं वाक्यं सगुणकर्मोत्पत्तिवाक्यं। वाक्ये एव ज्ञायते सगुणकर्मोत्पत्ति। सगुण गुणसहित, सगुण गुणसहित कर्म उत्पत्तिवाक्यं। गुणस्यापि विधानं भवति, कर्मणः अपि विधानं भवति इति ज्ञायते। बहु सुलभरूपेण दत्तमस्ति। कथम् इत्युक्ते सोमेन यजेत। सोमेन यजेत इति तु प्रसिद्धम् उदाहरणं भवति। अत्र सोमलता विशिष्टो यागो विधीयते। सोमलता विशिष्टः यागः विधीयते। सोमरूपद्रव्यम् अनन्तरं सोमरूपकर्म, सोमयागः इति अस्माभिः उच्यते। अर्थात् तत्र सोमलता विशिष्टः सोमयागः। गुणस्य विधानमस्ति। गुणः कः इत्युक्ते सोमलता, सोमरूपस्य गुणस्य विधानम्। अनन्तरं कर्मणः अपि विधानम्। यत्र उभयम् अप्राप्तमस्ति, अर्थात् कर्मणः अपि प्राप्तिः नास्ति, अनन्तरं गुणस्यापि प्राप्तिः नास्ति, तत्र विशिष्टविधिः इति अस्माभिः विशिष्टविधिविचार अवसरे ज्ञायते।
अत्रापि तथैव अस्ति। तत्र सोमरूपगुणस्यापि अप्राप्तिः स्यात्, सोमरूपकर्मणः अपि अप्राप्तिः स्यात्। पूर्वं यथा अग्निहोत्रं जुहोति इत्यत्र स्पष्टमासीत्, अनन्तरं दद्ना जुहोति इत्यत्र दधिरूपद्रव्यं स्पष्टमासीत्। अत्र तु स्पष्टता नास्ति। सोमेन यजेत इति वाक्यमस्ति, कस्य विधानं कथं विधानम् इति न ज्ञायते। अतः तत्र सोमेन यागेन इष्टं भावेत् इति वक्तुं न शक्यते। द्वयोः करणत्वं भवति, सोमस्यापि करणत्वं यागस्यापि करणत्वम्। अस्य विषये बहु वाक्यार्थः अस्ति। न्यायप्रकाशग्रन्थे सोमेन यजेत इति विषयम् अधिकृत्य एव प्रायः दशाधिकेषु पृष्ठेषु विचारः कृतः अस्ति। अत्र तथा नास्ति, सूक्ष्मरूपेण उक्तमस्ति। सोमेन यजेत इत्यत्र सगुणकर्मोत्पत्तिवाक्यम् इत्यनेन गुणस्य विधानं भवति, कर्मणः अपि विधानं भवति इति कृत्वा सगुणकर्मोत्पत्तिवाक्यस्य उदाहरणं किम् इत्युक्ते सोमेन यजेत। अत्र कीदृशः विधिः इत्युक्ते विशिष्टविधिः। कारणं किम् इत्युक्ते सोमलता विशिष्टः यागः अत्र विधीयते। सोमः अत्र द्रव्यत्वेनापि अन्वितः भवति, कर्मसंज्ञारूपेणापि विधानं भवति। अतः सगुणकर्मोत्पत्तिवाक्यम् इति। तत्र सोमवता यागेन इष्टं भावयेत् इति उच्यते। सोमेन यजेत इत्यत्र सोमवता यागेन इष्टं भावयेत्। सोमवता इत्यत्र सोमपदे मत्वर्थलक्षणाङ्गीकारः क्रियते, गत्यन्तराभावात् क्रियते। लक्षणस्वीकारः अपि दोषः एव। वेदवाक्यानाम् उपरि लक्षणं स्वीक्रियते चेत् दोषः भवति। अवगतम्? इदानीं वाक्यदोषं परिहाराय पदे कदाचित् दोषः भवति चेदपि चिन्ता नास्ति, एकं पदं खलु इति कृत्वा सोमपदे सोमवता यागेन इष्टं भावयेत् इति मत्वर्थलक्षणं मतुप्रत्ययः अत्र स्वीकृतः अस्ति। तदा सोमरूपद्रव्यस्य विधानं भवति। सोमलता विशिष्टः यागः इति अत्र स्वीकृतः अस्ति। एवं प्रकारेण विशिष्य ब्राह्मणवाक्येषु भेदः एतावत्पर्यन्तम् अत्र प्रदर्शितः अस्ति। अनन्तरं भवति सफलकर्मोत्पत्तिवाक्यं। पुनः सफलकर्मोत्पत्तिवाक्यं पश्यतु। सफलकर्मोत्पत्तिवाक्यं, फलसहितकर्म उत्पत्तिवाक्यं। फलबोधकं वाक्यं पृथक् अन्यत् नास्ति। अनेनैव वाक्येन फलस्यापि बोधः भवति, अनन्तरम् उत्पत्तिवाक्यमपि यागस्यापि विधानं वाक्यमस्ति। कुत्र इत्युक्ते क्वचित् कर्मोत्पत्तिवाक्यमेव फलसम्बन्धबोधकमपि भवति। यथा उद्भिदा यजेत पशुकामः श्रुतमस्ति। उद्भिदा यजेत पशुकामः नामधेयनिमित्त निरूपणावसरे उद्भिद्यागस्य गुणत्वेन प्रामाण्यं वा कर्मनामधेयत्वेन प्रामाण्यं वा इति विचारः कृतः आसीत्। तत्र उद्भिद् शब्दः उद्भिन्नामक गुणवाचकः। उद्भिद् शब्दः उद्भिद्यते भूमिः अनेन कनित्ररूपगुणवाचकः इति पूर्वपक्षं कृतमासीत्। अनन्तरम् उद्भिद्यते उत्पाद्यते फलम् अनेन पशुरूपफलम् अनेन इति कृत्वा यौगिकयुत्पत्त्या तावत् किम् अङ्गीकृतमस्ति? उद्भिद् सम्यकः यागः इति स्वीकृता आसीत्। पूर्वं नो चेत् किं भवति? मत्वर्थलक्षणाङ्गीकारः कर्तव्यः। यदि नामधेयः नाङ्गीक्रियते तर्हि उद्भिद्वता यागेन इष्टं भावयेत् इति वक्तव्यम्। मतु प्रत्ययः अङ्गीकर्तव्यः। सः दोषः। यदि नामकरणं नामधेयम् इति अङ्गीकुर्मः तत्र उद्भिन्नामकेन यागेन इष्टं भावयेत् इति साक्षात् सिद्ध्यति। अतः गुणत्वेन स्वीकारे मतुप्रत्ययः मत्वर्थलक्षण अङ्गीकर्तव्या इति भयात् नामधेयत्वम् इति उद्घोषितं। स एव अत्र उद्भिदा यजेत पशुकामः इत्यस्य तावत् सफलकर्मोत्पत्तिवाक्यत्वेन उदाहरणार्थं स्वीकृतमस्ति भाष्ये अत्र परिभाषाकारेण। अत्र उद्भिन्नामको यागो वाक्यान्तर अविहित एव पशुकामस्य पशुफलाय विधीयत इत्येकमेव इदं वाक्यं फलसाधनयोः
विधायकं फलसाधनयागविधायकमस्ति। फलस्यापि साधनं यागस्यापि विधानम् अनेनैव वाक्येन कृतमस्ति। उद्भिद्यागस्य विधायकं वाक्यम् अन्यत् किमपि नास्ति, अर्थात् उत्पत्तिविधिः नास्ति। अतः किं भवति, एतदेव वाक्यम् उत्पत्तिविधिमपि बोधयति, अनन्तरं फलमपि बोधयति, अधिकारविधिमपि विधिः इत्यपि उच्यते। तत्र उद्भिदायजेता पशुकामः इत्यत्र उत्पत्तिविधिः अपि अस्ति, अधिकारविधिः अपि अस्ति, फलबोधकत्वञ्च अस्ति, कर्म उत्पत्तिवाक्यञ्च एतदेव अस्ति इति कृत्वा अत्र सफलकर्मोत्पत्तिवाक्यम् इति विवरणं दत्तमस्ति। अनन्तरं विचारः भवति प्रयोगविधिः इति। प्रयोगविधिविषये अनन्तरं पश्यामः। प्रयोगविधिविचारः अनन्तरकक्षायां कदाचित् चिन्तयामः। सूर्यनारायणं वन्दे देवीं सुन्दरीं जगदात्माश्च निरन्तरम् अहं भजे।